श्री भैरवाष्टोत्तरशतनाम स्तोत्र ध्यानम्। उद्यद्भास्कर सन्निभं त्रिनयनं रत्नाङ्गरागसृजं स्मेरास्यं वरदं कपालमभयं शूलं दधानं करे। नीलग्रीवमुदारकौस्तुभधरं सीतांशुचाण्डोज्ज्वलं वन्दोकारुणवाससं भयहरं वन्दे सदा भैरवम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालश्च क्षेत्रदा क्षत्रियो विराट् शमशानवासी मासांसि खर्परासि स्मरान्तकः रक्तापानदा सिद्धा सिद्धि सिद्ध सेवितः कङ्कालाकालसमना कलाकाष्ठा तनोकवे त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कङ्काली धूम्रलोचनः अभिरुर्भैरवीनाथो भूतवो योगिनीपते धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागपासो व्योमकेशा कपालगे काला कपालमाली च कमनीया कलानिधि त्रिलोचनो ज्वलन्नेत्र शृकिनी च त्रिलोकवः त्रिनेत्रात्तनयो डिम्बः शान्तः शान्त जनप्रियः बटुको बटुवेशश्च खड्वाङ्गबलधारकः भूताध्यक्षा पशुपतिर्भिक्षुका परिचारकः धूर्तो दिगम्बरः शूरो हरिणः पण्डुलोचनः प्रशान्ता शान्तिदा शुद्धा शङ्करा प्रियबान्धवा अष्टमूर्ते निधि सस्या ज्ञानचक्षुस्तपो मया अष्टाधारा षडाधारा सर्पयुक्ता शिखीशका भूधरो भूधराधीशो भूपतिर्भूधरात्मजा कङ्कालधारि मुण्डी च अन्ध्रयज्ञोपवीतवान् जम्भणो मोहनस्तम्भी मारणक्षोभणस्तथा शुद्धनीराजनप्राख्यो दैत्यः मुण्डभूषिता बलिभुग् बलिभुग्नाथो बालो बालपराक्रमः सर्वमत्तारणो दुर्गो दुष्टभूतनिसेविता कामी कलानिधि कान्ता कामनी वस्कृद्वसि सर्वसिद्धिप्रदो वैद्या प्रभो विष्णुर्ऋतिर्वहि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः मया ते कथितं देवी रहस्यं सर्वकामदं या इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चित् दोषाणां च भयं नहि न शत्रुतो भयं किञ्चित् प्राप्नुयान् मानवा क्वचित् पातकानां भयं नैव या पठे स्तोत्रमुत्तमम्।